Jai Mata Di. Durga Ashtami Puja and Bhandara. Performed on every Ashtami at Shiv Narayani Dham Temple by AskGanesha.com. On the auspicious day of Masik Durgashtami every month, we organize a puja at Shiv Narayani Dham Temple, Rohini, Delhi. We distribute food bhandara to people. In the evening, special distribution is done for poor and needy people. Here are the pics and videos of Durgashtami Puja done this month. You can also send your prayers for the next month puja. Link given in the description. जगतोऽखिलस्य विश्वेश्वरपादिविश्वं त्वमीश्वरी देवी चराचरस्य ॐ सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधिके शरण्ये त्र्यम्बिके गौरी नारायणी नमोऽस्तुते शरणागतदीनार्थपरित्राणाय परायणे सर्वस्यार्तिहरे देवी नारायणी। मनोहरं विरेवनं सुरश्रेष्ठचन्दनं प्रतिगृहतां कामनः यः कामनिहृद्यं कामनिः कामशं भवेत् कुङ्कुमस्यैव समदेवो विहारः परमेश्वरिः अक्षता शिरश्रेष्ठा कुङ्कुमास्ता सुशोभिता मया निवेदिता भक्त्या विहारः परमेश्वरिः ॐ जगदम्बिकायै अक्षतं समर्पयामि पुण्यफलं समर्पयामि। सूर्यो वजायत श्रोत्राद्वायश्च प्राणस्य मुखाद्यग्निरजायत राज्यं समर्प्य संयुक्तं बन्धिनायोजितं मया दीपं गृहाण देवेश त्रैलोक्यतिमिरापहम् ॐ नमस्तेऽम्बिकायै नमो नमः। दीपम् आग्रापयामि दीपं दर्शयामि दीपं समर्पयामि। रूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु मातृरूपेण संस्थिता नमस्तस्यै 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 नमो नमः। मन्त्रहीनं क्रियाहीनं भक्तिहीनं सुरेश्वरी यत्पूजितं मया देवी परिपूर्णं तदस्तु मे। ॐ जगदम्बिकायै